इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्य वार्ताः। निर्वाचनायोगेन मणिपुरस्य 12 मतदानकेन्द्राणां मतदानं निरस्तीकृत्य मार्चमासस्य 5 दिनांके पुनर्निर्वाचनाय निर्णयो दत्तः। क्वाड नेतृणां सम्मेलनस्य आभासीय सत्रे प्रधानमन्त्री नरेन्द्रमोदी प्रतिभागितां करिष्यति, यत्र जो बाइडेन, स्कॉट मॉरिसन, फुमियो किशिदादयः नेतारः भविष्यन्ति। युक्रेनतः स्वदेशीय जनान् प्रत्यावर्तयितुं भारतीय वायुसेनायाः भारतीय विमानसेवायाश्च 21 वायुयानानि जननिष्कासने लग्नाः। रूस युक्रेनयोः द्वितीया चक्रीया वार्ता बेलारूसे भविता। संयुक्तराष्ट्रसंघेनोक्तं यत् 10 लक्षाधिकजनाः रूसदेशीय सैन्याक्रमणानन्तरं युक्रेनदेशं त्यक्तवन्तः। राष्ट्रव्यापी सूच्यौषधकरण अभियानान्तर्गतम् आराष्ट्रम् 78,00,000+ सूच्यौषधं लब्धवन्तः। स्वस्थतामितिश्च 98.62% अस्ति। अपि च क्रीडावार्तासु, क्रिकेट निकषस्पर्धायां भारत श्रीलंकयोः संघर्षः श्वारभ्य मोहाल्यां समारप्स्यते। आईसीसी महिला क्रिकेट विश्व चषक स्पर्धा अपि श्वस्तनादारभ्य न्यूजीलैंड देशे आरप्स्यते। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। अद्य संध्यायां मणिपुर निर्वाचनस्य द्वितीय चरणीय मतदानाय प्रचाराभियानं समाप्स्यते। चरणेऽस्मिन् 10 जनपदानां 20 आसन्देभ्यः शनिवासरे मतदानं भविष्यति, यस्मिन् 92 जनाः प्रतिभागित्वं कुर्वन्तः सन्ति, येष् 2 महिले स्तः। ध्यातव्यमस्ति यत् विगतमासस्य अन्तिमे दिने जातेष् निर्वाचनेष् 12 मतदानकेन्द्राणां निर्वाचनं निर्वाचनायोगेन निरसिता, तत्र पुनर्मतदानं मार्चमासस्य 5 दिनांके भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी अद्य क्वाड इत्यस्य समूहस्य नेतृभिः साकम् आयोज्यमाणे उपवेशने भागं गृहीष्यति। अस्मिन् उपवेशने अमेरिकायाः राष्ट्रपतिः जो बाइडेनः, ऑस्ट्रेलियायाः प्रधानमन्त्री स्कॉट मॉरिसन, जापानस्य प्रधानमन्त्री फुमियो किशिदा च उपस्थिताः भविष्यन्ति। उपवेशने हिन्दप्रशान्तक्षेत्रस्य महत्वपूर्णेष् घटनाक्रमेष् विचारविमर्शः समनुष्ठास्यते। युक्रेन देशस्थानां स्वदेशीयानां निकासोपक्रमे निकटस्थेभ्यः देशेभ्यः 21 वायुयानानि अद्यारभ्य सञ्चालयिष्यन्ते। एतानि यानानि ततः 35,000+ स्वदेशं प्रापयिष्यन्ति इति नागरिक उड्डयन मन्त्री श्री ज्योतिरादित्य सिंधिया एकस्मिन् ट्वीट सन्देशे उक्तवान्। ऑपरेशन गंगा इत्यस्य अभियानस्य अन्तर्गतं युक्रेने अवरुद्धान् भारतीयान् गृहीत्वा भारतीय वायुसेनायाः 4 C-17 इत्याख्यानि विमानानि देहल्याः समीपे हिंडन एयरबेस स्थलं सम्प्राप्तानि। अवधेयमस्ति यत् रोमानियायाः राजधानी बुखारेस्टतः 200 भारतीयाः अद्य प्रातःकाले एव हिंडन एयरबेस नामकं वायुस्थलं सम्प्राप्ताः। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्रालयेन युक्रेने भारतीय छात्राणां बन्धनस्य भ्रामक सूचना निरस्तीकृता। प्रसारितानां भ्रामक सूचनानां खण्डनं कृत्वा विदेशमन्त्रालयस्य प्रवक्ता
आरिन्नम बागची समुदीरितवान् यत् यूक्रेन स्थितस्य भारतीय दूतावासस्य नागरिकैः सह विदेशमन्त्रालयः नैरन्तर्येण सम्पर्के अस्ति। अनेन कथितं यत् यूक्रेनस्य अधिकारिणां सहयोगेन ह्यः अनेके विद्यार्थिनः खारकीवतः निष्कासिताः। असौ पुनः अकथयत् यत् भारतेन यूक्रेनस्य अधिकारिभिः विशेषरेलयानस्य अपि अनुरोधः कृतः। सहैव भारतीय सर्वकारः रूस, रोमानिया, पोलैण्ड, स्लोवाकिया, मोल्दोवानां क्षेत्राणां देशैः समं समन्वयं करोति। अन्ते च भारतेन यूक्रेनस्य अधिकारिणां प्राप्तानां सहाय्यानां अपि प्रशंसा विहिता। अद्य विदेशमन्त्री सुब्रह्मण्यम जयशंकरः सूचितवान् यत् मन्त्रालयस्य संसदीय परामर्श समितिः यूक्रेन देशीय स्थितिम् आलक्ष्य मन्त्रणाम् अकरोत्। सः स्वकीयायां ट्वीट श्रृंखलायाम् अकथयत् यत् यूक्रेन देशीय स्थिति विषये मानवीयतां पक्षम् अधिकृत्य समीचीना चर्चा अभवत्। समित्या सबलं स्पष्टं कृतं यत् कथमपि ततः स्वदेशीया जना आनेतव्या। मन्त्रिणा एतदपि उक्तं यत् राष्ट्रिया चेतना सांबादिक नीतौ अस्ति। अनन्तरं कांग्रेसदलस्य सांसदेन शशि थरूरेण उक्तं यत् एकविंशतिः सदस्यात्मकस्याः समितेः उपवेशनं सकारात्मकं मतैक्यात्मकं च आसीत्। तेन विदेशमन्त्रिणा सह तस्य सहकर्मिणाम् अपि प्रशंसा कृता। विषयेऽस्मिन् सर्वे एकमतिनः आसन् यत् कथमपि सर्वे भारतीयाः सकुशलं प्रत्यावर्तितव्याः। उत्तरप्रदेशे विधानसभानिर्वाचनस्य षष्ठमचरणीय मतदानं सम्पन्नम्। मतदानं सन्ध्यायां षड्वादनं यावत् प्राचलत्। चरणेऽस्मिन् दशजनपदानां सप्तपञ्चाशत् आसन्देभ्यः मतदानम् आसीत्। प्रदेशोऽयं सप्तचरणीय मतदानस्य साक्षीभूतः भविष्यति। अष्टसप्तति अधिक एकशत कोटितः अधिकजनाः राष्ट्रव्यापि सूच्यौषधीकरण अभियानान्तर्गतं सूच्यौषधं लब्धवन्तः। स्वास्थ्यमन्त्रालयेन उक्तं यत् विगतास् चतुर्विंशतिहोरास् त्रयाशीतिसहस्राधिक एकविंशतिः लक्षात्मकानि सूच्यौषधानि जनाः प्राप्तवन्तः। मन्त्रालयेन एतदपि उक्तं यत् एकषष्ट्योत्तर पञ्चशताधिक षड्सहस्रं जनाः नूतनत्वेन संक्रमिताः सन्तीति विगतदिवसस्य समाकलनमस्ति। स्वस्थतामितिश्च सम्प्रति 98.62% अस्ति। अद्य विश्व वन्य जीव दिवसः अस्ति। दिवसोऽयं वन्यजीवानां पादपानां च सुरक्षाम् अभिलक्ष्य सञ्चेतनाभिवृद्धये परिपाल्यते। मार्चमासस्य तृतीयः दिवसः एव विश्व वन्यजीव दिवसत्वेन परिपाल्येत् इत्यस्य निर्णयः त्रयोदशोत्तर 2000तमवर्षस्य दिसम्बर मासस्य 20 दिनांके संयुक्तराष्ट्रसंघेन गृहीतः। अन्ते क्रीडा वार्तासु द्वादशतमा आईसीसी महिला क्रिकेट विश्वचषक प्रतिस्पर्धा शुक्रवासरतः न्यूजीलैण्ड देशे समारप्स्यते। अस्यां विश्वचषक प्रतिस्पर्धायां 8 दलानि प्रविष्टानि। प्रतिस्पर्धाः न्यूजीलैण्डस्य 31 स्थलेषु क्रीडिष्यन्ते। भारत श्रीलंकयोः मध्ये द्वितीय क्रिकेट निकषस्पर्धायाः श्रृंखलायाः प्रथमा प्रतिस्पर्धा श्वः मोहाली क्रीडांगणे क्रीडिष्यते। भारतस्य रोहित शर्मा अस्यां प्रतिस्पर्धायां दलनायकस्य भूमिकायां भविष्यति। प्रियाः श्रोतारः, अन्ते मुख्यवार्ताः पुनरेकवारम्। निर्वाचनायोगेन मणिपुरस्य 12 मतदानकेन्द्राणां मतदानं निरस्तीकृत्य मार्चमासस्य 5 दिनांके पुनर्निर्वाचनाय निर्णयो दत्तः। क्वाड नेतृणां सम्मेलनस्य आभासीय सत्रे प्रधानमन्त्री नरेन्द्रमोदी प्रतिभागितां करिष्यति, यत्र जो बाइडेन, स्कॉट मॉरिसन, फूयू किशिदादयः नेतारः भविष्यन्ति। यूक्रेनतः स्वदेशीय जनान् प्रत्यावर्तयितुं भारतीय वायुसेनायाः भारतीय विमानसेवायाश्च 21 वायुयानानि जननिष्कासने लग्नाः सन्ति। रूस यूक्रेनयोः द्वितीया चक्रीया वार्ता बेलारूसे भविष्यति। संयुक्तराष्ट्रसंघेनोक्तं यत् 10 लक्षाधिकजनाः रूसदेशीय सैन्याक्रमणानन्तरं यूक्रेनदेशं त्यक्तवन्तः। राष्ट्रव्यापि सूच्यौषधीकरण अभियानान्तर्गतं आराष्ट्रं 8 लक्षोत्तर 100 कोट्यधिकजनाः सूच्यौषधं लब्धवन्तः। स्वस्थतामितिश्च 98.62% अस्ति इति वार्ताः।